श्री गणेशाय नमः। वन्देऽहं शीतलां देवी रासवसथां दिगम्बरां मार्जनीकलशोपेतां शुभ्रालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामा सद्य निवर्तेत विस्फोटकभयं महत्। शीतले शीतले चेति यो ब्रूयाद् द्वारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। यशत्वामुदकमद्य तु धृत्वा पूज्यते नरः विस्फोटकभयं घोरं ग्रहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रनष्टचक्षुषः पूसत्वा माहुर्जीवन औषधम्। शीतले तनुजां रोगान् नृणां हर्षितु सत्यजान् विस्फोटक विधीर्णानां त्वमेका अमृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति सक्षयम्। न मन्त्रा न औषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले दात्रीं नान्यं पश्यामि देवतां। मृणालतन्तु सदर्शीं नाभिर्हृन्मध्ये संस्थितां जसत्वा सचिन्त्य देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः पठेत् सदा विस्फोटकभयं घोरं ग्रहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धा भक्तिसमन्विते उपसर्ग विनाशाय परं स्वसत्यजनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलाय नमो नमः। वन्देऽहं शीतलां देवी रासवसथां दिगम्बरां मार्जनीकलशोपेतां शुभ्रालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामा सद्य निवर्तेत विस्फोटकभयं महत्। शीतले शीतले चेति यो ब्रूयाद् द्वारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। यशत्वामुदकमद्य तु धृत्वा पूज्यते नरः विस्फोटकभयं घोरं ग्रहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रनष्टचक्षुषः पूसत्वा माहुर्जीवन औषधम्। शीतले तनुजां रोगान् नृणां हर्षितु सत्यजान् विस्फोटक विधीर्णानां त्वमेका अमृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति सक्षयम्। न मन्त्रा न औषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले दात्रीं नान्यं पश्यामि देवतां। मृणालतन्तु सदर्शीं नाभिर्हृन्मध्ये संस्थितां जसत्वा सचिन्त्य देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः पठेत् सदा विस्फोटकभयं घोरं ग्रहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धा भक्तिसमन्विते उपसर्ग विनाशाय परं स्वसत्यजनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलाय नमो नमः। वन्देऽहं शीतलां देवी रासवसथां दिगम्बरां मार्जनीकलशोपेतां शुभ्रालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामा सद्य निवर्तेत विस्फोटकभयं महत्।
शीतले शीतले चेति यो ब्रूयाद् द्वारपीडितः विस्फोटक भयं घोरं क्षिप्रं तस्य प्रणश्यति। यशत्वामुदक मध्य तु धृत्वा पूज्यते नरः विस्फोटक भयं घोरं ग्रहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च कनष्टचक्षुषा पूसत्वा माहुर्जीवन औषधम्। शीतले तनुजां रोगान् नृणां हर्षिदु सत्यजान् विस्फोटक विधीर्णानां त्वमेका अमृतवर्षिणी। गलगण्ड ग्रहारोगा ये चान्य दारुणा नृणां त्वदनुध्यान मात्रेण शीतले यान्ति सक्षयम्। न मन्त्रा न औषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले दात्रीं नान्यं पश्यामि देवताम्। मृणालतन्तु सदर्शीं नाभिर्हृन्मध्ये संस्थितां जसत्वा सचिन्त्य देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः पठेत् सदा विस्फोटक भयं घोरं ग्रहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धा भक्ति समन्विते उपसर्ग विनाशाय परं स्वसत्यजनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलाय नमो नमः। वन्देऽहं शीतलां देवी रासवसथां दिगम्बरां मार्जनीकलशोपेतां शुभ्रालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटक भयं महत्। शीतले शीतले चेति यो ब्रूयाद् द्वारपीडितः विस्फोटक भयं घोरं क्षिप्रं तस्य प्रणश्यति। यशत्वामुदक मध्य तु धृत्वा पूज्यते नरः विस्फोटक भयं घोरं ग्रहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च कनष्टचक्षुषा पूसत्वा माहुर्जीवन औषधम्। शीतले तनुजां रोगान् नृणां हर्षिदु सत्यजान् विस्फोटक विधीर्णानां त्वमेका अमृतवर्षिणी। गलगण्ड ग्रहारोगा ये चान्य दारुणा नृणां त्वदनुध्यान मात्रेण शीतले यान्ति सक्षयम्। न मन्त्रा न औषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले दात्रीं नान्यं पश्यामि देवताम्। मृणालतन्तु सदर्शीं नाभिर्हृन्मध्ये संस्थितां जसत्वा सचिन्त्य देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः पठेत् सदा विस्फोटक भयं घोरं ग्रहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धा भक्ति समन्विते उपसर्ग विनाशाय परं स्वसत्यजनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलाय नमो नमः। वन्देऽहं शीतलां देवी रासवसथां दिगम्बरां मार्जनीकलशोपेतां शुभ्रालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटक भयं महत्। शीतले शीतले चेति यो ब्रूयाद् द्वारपीडितः विस्फोटक भयं घोरं क्षिप्रं तस्य प्रणश्यति। यशत्वामुदक मध्य तु धृत्वा पूज्यते नरः विस्फोटक भयं घोरं ग्रहे तस्य न जायते। शीतले ज्वरदग्धस्य
पूतिगन्धयुतस्य च तन्नष्टचक्षुषः पूषत्वा माहुर्जीवन औषधम् शीतले तनुजां रोगान् नृणां हर्षिदु सत्यजान् विस्फोटक विधीर्णानां त्वमेका अमृतवर्षिणी गलगण्ड ग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति सक्षयम् नामन्त्रा न औषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले दात्रीं नान्यं पश्यामि देवतां मृणालतन्तु सद्दर्शीं नाभिर्हृन्मध्ये संस्थितां जसत्वा सचिन्त्य देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः पठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धा भक्तिस्मन्विते उपसर्ग विनाशाय परं स्वसत्यजनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलाय नमो नमः वन्देऽहं शीतलां देवी रासवसतां दिगम्बरां मार्जनीकलशोपेतां शुभ्रालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयं महत् शीतले शीतले चेति यो ब्रूयाद् द्वारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति यशत्वामुदकमद्य तु धृत्वा पूज्यते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च तन्नष्टचक्षुषः पूषत्वा माहुर्जीवन औषधम् शीतले तनुजां रोगान् नृणां हर्षिदु सत्यजान् विस्फोटक विधीर्णानां त्वमेका अमृतवर्षिणी गलगण्ड ग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति सक्षयम् नामन्त्रा न औषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले दात्रीं नान्यं पश्यामि देवतां मृणालतन्तु सद्दर्शीं नाभिर्हृन्मध्ये संस्थितां जसत्वा सचिन्त्य देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः पठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धा भक्तिस्मन्विते उपसर्ग विनाशाय परं स्वसत्यजनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलाय नमो नमः वन्देऽहं शीतलां देवी रासवसतां दिगम्बरां मार्जनीकलशोपेतां शुभ्रालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयं महत् शीतले शीतले चेति यो ब्रूयाद् द्वारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति यशत्वामुदकमद्य तु धृत्वा पूज्यते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च तन्नष्टचक्षुषः पूषत्वा माहुर्जीवन औषधम् शीतले तनुजां रोगान् नृणां हर्षिदु सत्यजान् विस्फोटक विधीर्णानां त्वमेका अमृतवर्षिणी गलगण्ड ग्रहारोगा ये चान्ये दारुणा नृणां
त्वदनुध्यानमात्रेण शीतले यान्ति सक्षियम् न मन्त्रा न औषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले दात्रीं नान्यं पश्यामि देवताम् मृणालतन्तु सद्दर्शीं नाभिर्हृन्मध्ये संस्थितां जसत्वा सचिन्त्य देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः पठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धा भक्तिस्मन्विते उपसर्ग विनाशाय परं स्वसत्यजनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलाय नमो नमः वन्देऽहं शीतलां देवी रासवसतां दिगम्बरां मार्जनीकलशोपेतां शुभ्रालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामा सद्य निवर्तेत विस्फोटकभयं महत् शीतले शीतले चेति यो ब्रूयाद् द्वारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति यशत्वामुदकमद्य तु धृत्वा पूज्यते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रनष्टचक्षुषः पूसत्वा माहुर्जीवन औषधम् शीतले तनुजां रोगान् नृणां हर्षिदु सत्यजान् विस्फोटक विधीर्णानां त्वमेका अमृतवर्षिणी गलगण्ड ग्रहारोगा ये चान्य दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति सक्षियम् न मन्त्रा न औषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले दात्रीं नान्यं पश्यामि देवतां मृणालतन्तु सद्दर्शीं नाभिर्हृन्मध्ये संस्थितां जसत्वा सचिन्त्य देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः पठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धा भक्तिस्मन्विते उपसर्ग विनाशाय परं स्वसत्यजनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलाय नमो नमः वन्देऽहं शीतलां देवी रासवसतां दिगम्बरां मार्जनीकलशोपेतां शुभ्रालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामा सद्य निवर्तेत विस्फोटकभयं महत् शीतले शीतले चेति यो ब्रूयाद् द्वारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति यशत्वामुदकमद्य तु धृत्वा पूज्यते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रनष्टचक्षुषः पूसत्वा माहुर्जीवन औषधम् शीतले तनुजां रोगान् नृणां हर्षिदु सत्यजान् विस्फोटक विधीर्णानां त्वमेका अमृतवर्षिणी गलगण्ड ग्रहारोगा ये चान्य दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति सक्षियम् न मन्त्रा न औषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले दात्रीं नान्यं पश्यामि देवतां मृणालतन्तु सद्दर्शीं नाभिर्हृन्मध्ये संस्थितां जसत्वा सचिन्त्य देवी
तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः पठेत् सदा विस्फोटकभयं घोरं ग्रहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धा भक्तिस्मन्विते उपसर्ग विनाशाय परं स्वसत्ये जनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलाय नमो नमः। वन्देऽहं शीतलां देवी रासवसतां दिगम्बरां मार्जनीकलशोपेतां शुभ्रालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामा सद्य निवर्तेत विस्फोटकभयं महत्। शीतले शीतले चेति यो ब्रूयाद् द्वारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। यशत्वामुदकमद्य तु धृत्वा पूज्यते नरः विस्फोटकभयं घोरं ग्रहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च कनष्टचक्षुषः पूसत्वा माहुर्जीवन औषधम्। शीतले तनुजां रोगान् नृणां हर्षितु सत्यजान् विस्फोटक विधीर्णानां त्वमेका अमृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति सक्षयम्। नामन्त्रा न औषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले दात्रीं नान्यं पश्यामि देवतां। मृणालतन्तु सद्दर्शीं नाभिर्हृन्मध्ये संस्थितां जसत्वा सचिन्त्य देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः पठेत् सदा विस्फोटकभयं घोरं ग्रहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धा भक्तिस्मन्विते उपसर्ग विनाशाय परं स्वसत्ये जनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलाय नमो नमः। वन्देऽहं शीतलां देवी रासवसतां दिगम्बरां मार्जनीकलशोपेतां शुभ्रालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामा सद्य निवर्तेत विस्फोटकभयं महत्। शीतले शीतले चेति यो ब्रूयाद् द्वारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। यशत्वामुदकमद्य तु धृत्वा पूज्यते नरः विस्फोटकभयं घोरं ग्रहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च कनष्टचक्षुषः पूसत्वा माहुर्जीवन औषधम्। शीतले तनुजां रोगान् नृणां हर्षितु सत्यजान् विस्फोटक विधीर्णानां त्वमेका अमृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति सक्षयम्। नामन्त्रा न औषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले दात्रीं नान्यं पश्यामि देवतां। मृणालतन्तु सद्दर्शीं नाभिर्हृन्मध्ये संस्थितां जसत्वा सचिन्त्य देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः पठेत् सदा विस्फोटकभयं घोरं ग्रहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धा भक्तिस्मन्विते उपसर्ग विनाशाय परं स्वसत्ये जनं महत्।
शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलाय नमो नमः।